ओम विश्वानि देव सवितर्तुरितानि परासुव यद्भद्रं तन्न आसुव। सर्वेभ्यः श्रोतृभ्यः नमः। गतपाठे अस्माभिः यद्यत् पठितं तत् स्मरामः। गतपाठे तत्र स्त्रियाः पुंवद्भाषितपुंसगादनु स्त्रियामपूरणी प्रियादिषु इति सूत्रे यः प्रतिषेधः उक्तः तस्य प्रतिषेधविषये अस्माभिः अग्रे विधानं पठितम्। तत्र सद्यः पूरणी प्रत्यये पूरणी परतः पूरण्यां परतः नाम पूर्णप्रत्ययान्तः यस्य शब्दस्य अन्ते तस्य स्त्रीलिङ्गः शब्दः यदा परतः भवति बहुव्रीहौ तदा तत्र पुंवद्भावप्रतिषेधः भवति। कल्याणी पञ्चमा रात्रयः इति उदाहरणं तत्र दृष्टं। किञ्च तस्मिन्नेव सन्दर्भे तत्र समासान्तप्रत्ययः अप् इति प्रत्ययः अपूर्णी प्रमाण्योः इत्यनेन पठितः। अतः कल्याणी पञ्चमाः रात्रयः इति उदाहरणं साधितम्। तत्र च कश्चन विशेषः विचारः वार्तिककारेण उक्तः। नाम पुंवद्भावप्रतिषेधः अप् प्रत्ययश्च प्रधानपूरण्यामेव भवति। गौणी पूरणी यत्र भवति परतः तत्र तु अयं निषेधः न भवति। तत्र अस्माभिः कथं क्व बहुव्रीहौ पूरण्याः कथञ्च प्राधान्यं भवति कथञ्च गौणत्वं भवति इति तत्र कल्याणी पञ्चमा रात्रयः इत्यत्र कल्याणपञ्चमीकः पक्षः इत्यत्र च विस्तरेण सः विषयः पठितः। ततश्च यत्र तु पूरण्याः प्राधान्यं न भवति तत्र अप् प्रत्ययोऽपि न भवति। अतः तत्र अन्यः समासान्तप्रत्ययः भवति स च कप् इति प्रत्ययः भवति। सः प्रत्ययः नज्रुतश्च इत्यनेन सूत्रेण अस्माभिः कल्याणी पञ्चमीकः इति रूपसाधनाय विहितः पठितः तत्सूत्रम् अस्माभिः पठितम्। तत्रैव केणः इत्यनेन ह्रस्वस्य प्राप्तिः अभूत्, परन्तु नकपि इत्यनेन तस्य ह्रस्वस्य निषेधोऽपि अस्माभिः पठितः। प्रकृते केणः इत्यस्य यद्यपि निषेधः एव तथापि तस्य चारितार्थ्यं तु अन्यत्र पर्याप्तं वर्तते। तद्वयं प्राक्तनप्रकरणेषु अपि पठितवन्तः स्मः। अग्रेपि पठिष्यते। स्त्रीप्रत्ययप्रकरणे विशेषेण अस्माभिः तस्य सूत्रस्य प्रवृत्तिः पठिता आसीत्। प्रकृते प्राप्तिः अतः निषेधः कृतः। प्राप्तिव्याजेन तस्य उपस्थितिः दर्शिता, अपि च तस्य निषेधोऽपि प्रकृते एव दर्शितः। इदानीं वयं सूत्रे उक्तं प्रतिषेधान्तरं यदस्ति तद्विषये पठामः। सूत्रे अन्यः प्रतिषेधः उक्तः अस्ति अप्रियादिषु। अपूर्णी प्रियादिषु इत्यनेन पदेन अप्रियादिषु तत्र नाम प्रियादिगणे पठिताः सन्ति ये शब्दाः ते यदा परतः भवन्ति तदा अपि स्त्रियाः पुंवत् न भवति इति तत्र उच्यते। तर्हि तद्विषये इदानीम् अस्माभिः अग्रे पठनीयम् अस्ति। कथयति व्याख्याता किं तदेवम् अपूर्णी प्रियादिषु इत्यत्र पूर्णी विषयं प्रपञ्च्य प्रियादिषु परेषु पुंवद्भावनिषेधस्य प्रयोजनं पृच्छति। किम्
अप्रियादिषु किमिति नाम अप्रियादिषु इति कुतः उक्तम् तद् एतदर्थमेव उक्तम् यत् प्रियादिगणे पठितेषु शब्देषु परेषु पुंवदभावः यथा न स्यात् एवं खलु तत्र उदाहरणं भवति कल्याणी प्रियः इति तस्य कथं विग्रहः कल्याणी प्रिया यस्य सः कल्याणी प्रियः इति भवति प्रकृते स्त्रियाः पुंवदभाषितपुंसकादनौ स्त्रियामपूर्णी प्रियादिषु इत्यनेन सूत्रेण इति सूत्रस्य विधानेन तत्र पुंवदभावस्य प्राप्तिः जायते कुतः कल्याणी इत्यत्र तस्य भाषितपुंसकत्वं वर्तते अतः कल्याणप्रिया इति स्यात् परन्तु प्रयोगस्तु अपेक्षितः कल्याणी प्रियः इत्येव अतः प्रकृते पुंवदभावः न भवतु इति तत्र सूत्रे अप्रियादिषु अपूर्णी प्रियादिषु इति निषेधः उक्तः निषेधसामर्थ्यात् कल्याणी प्रियः इत्यत्र तु पुंवदभावो न भवति इति ज्ञातव्यम् अग्रे कथयति तत्र प्रियादिगणं पठति यद्यपि अस्माभिरपि अयं गणः पुंवदस्त्रिया पुंवद इत्यादि सूत्रपठन इति सूत्रारम्भसमये पठितः आसीत् पुनरपि सः गणः अत्र मूलकारेण पठ्यमानः अस्ति अतः वयं पुनरपि पठामः तत्र किं प्रिया मनोज्ञा कल्याणी सुभगा दुर्भगा भक्तिः सचिवा स्वसा कान्ता क्षान्ता समा चपला दुहिता वामा अबला तनया इति प्रियादिगणे इमे शब्दाः भवन्ति अग्रे कश्चन विचारः किमुच्यते चेत् ननु भक्तिशब्दस्य प्रियादिषु पाठे दृढा भक्तिर्यस्य सः दृढभक्तिः इत्यत्र कथं पुंवत्वम् एवं खलु भक्तिशब्दः प्रियादिषु पठितः अधुनैव अस्माभिः गणः पठितः पश्यन्तु सुभगा दुर्भगा भक्तिः अतः दृढा भक्तिर्यस्य यथा कल्याणी प्रिया यस्य इत्यत्र तत्र पुंवदभावः न कृतः कल्याणी प्रियः इत्येव भवति एवमेव दृढा भक्तिः यस्य तस्य पुंवदभावः कथं दृढभक्तिः इति प्रयोगः श्रूयते सः प्रयोगः न खलु स्यात् इत्यत आह किमाह मूले किं सामान्येन पुंसकमिति आश्रित्य इति शेषः नाम सामान्येन पुंसकस्य आश्रयणं स्वीकृत्य दृढभक्तिः इत्यपि प्रयोगः भवितुम् अर्हति इत्यर्थः दृढमिति कथयति अग्रे किम् दृढं भक्तिः यस्य सः दृढभक्तिः इति खलु कथयति पदसंस्कारपक्षे व्याख्याता कथयति पदसंस्कारपक्षे सामान्यपरत्वम् आश्रित्य दृढशब्दः नपुंसकलिङ्गः व्युत्पाद्यः पदस्य संस्कारपक्षे नाम यदा तस्य भक्तेः दृढतायाः विशेष्य तत्र स्त्रीत्वस्य अथवा अथवा पुल्लिङ्गत्वस्य अज्ञानात् अथवा अविवक्षया सामान्य नपुंसकम् इति नियमम् आश्रित्य दृढशब्दस्य तत्र नपुंसकत्व यथा मृदु पचति इत्यादौ अस्माभिः मृदु इत्यस्य सामान्यत्वेन नपुंसकत्वं कर्मत्वं द्वितीया च पठिता तद्वत् प्रकृते अपि
दृढ इति शब्दस्य सामान्येन नपुंसकत्वम् आश्रित्य नाम सः दृढशब्दः नपुंसकलिङ्गः व्युत्पाद्यः इति पदसंस्कारपक्षे नाम पदस्य संस्कारपक्षः यः वर्तते तस्मिन् पक्षे पदस्य संस्कारः नाम तदेव पदस्य लिङ्गविशेषस्य अनुपस्थितौ इदं पदम् अस्मिन् एव लिङ्गे इति अनुपस्थितौ अथवा भक्तिः इति शब्देन या यद् भजन कर्म अथवा भजन क्रिया या ज्ञायमाना वर्तते तां प्रति दृढशब्दस्य नपुंसकत्वेन कर्मीभूतस्य दृढशब्दस्य नपुंसकत्वेन सामान्य नपुंसकम् इति नियमेन तत्र नपुंसकत्वं मन्तव्यम् इत्यर्थः। कथयति ततस्तस्य भक्तिशब्देन अन्वये तथा तादृशस्य नपुंसकलिङ्गस्थस्य दृढशब्दस्य भक्तिशब्देन अन्वये सम्बन्धे सति पूर्वप्रवृत्तं नपुंसकत्वं नापैति अतः नपुंसकत्वस्य तस्य अपायो न भवति कुतः लिङ्गविशेषस्य अविवक्षितत्वात् नाम लिङ्गविशेषः तत्र अविवक्षितः वर्तते नाम वस्तुतः पदसंस्कारः नाम तदेव तत्र तस्य लिङ्गविशेषस्य अविवक्षा एव तत्र लिङ्गविशेषस्य अस्माभिः विवक्षा न क्रियते तर्हि अविवक्षत्वादेव तस्य सामान्य नपुंसकत्वम् इति अस्माभिः व्यवह्रियते एवं खलु। तत्र वदति वेदाः प्रमाणम् इति वत् नाम वेदाः प्रमाणम् इति यथा व्यवह्रियते तद्वत् इति तत्र वेदाः इति तु विशेष्यपदम् परन्तु प्रमाणम् इति विशेषणपदम् तस्य सामान्य नपुंसकत्वात् विधीयते इति यद्यपि तत्र नपुंसकत्वस्य चरितार्थत्वाय अतीव विस्तरः विचारः व्युत्पत्तिवादग्रन्थे तत्र प्रतिपाद्यते तार्किकैः नैयायिकैः परन्तु तद्वत् प्रकृते वयमपि अस्य दृढशब्दस्य नपुंसकत्वं सामान्य नपुंसकम् इत्याश्रित्य वक्तुं शक्नुमः। अतः तत्र दृढं भक्तिः यस्य सः दृढभक्तिः इति भवितुम् अर्हति। तत्र दृढ इति शब्दः तर्हि दृढभक्ति इत्यत्र दृढ इति पदं स्त्रीलिङ्गे एव नास्ति अतः तत्र स्त्रीलिङ्गे एव यदि तन्नास्ति तर्हि पुंवद्भावस्य तत्र प्राप्तिरेव नास्ति पुंवद्भावस्य यदि प्राप्तिरेव नास्ति तर्हि किम् अप्रियादिषु इति निषेधेन अतः दृढभक्तिः इति तत्र लिङ्गविशेषस्य अविवक्षया दृढ इत्यस्य सामान्ये नपुंसकत्वेन दृढभक्तिः इति प्रयोगः शक्यः साधयितुम् एवं खलु। तत्र कथयति अग्रे अत्र चार्थे नाम एतादृशे अर्थे स्वीकार्ये पस्पशाह्निके शक्यञ्च अनेन श्वमांसादिभिरपि क्षुत् प्रतिहन्तुम् इति प्रयोगः लिङ्गम् एतादृशव्यवस्थायां नाम तत्र विशेषणस्य विशेषणरूपस्य तत्र लिङ्गविशेषस्य अविवक्षत्वात् सामान्ये नपुंसकत्वेन व्यवहारे भाष्यस्य पस्पशाह्निके कृतः अयं प्रयोगः प्रमाणरूपः वर्तते। कः पश्यन्तु ध्यानेन शक्यञ्च अनेन मांसादिभिरपि क्षुत् प्रतिहन्तुम् नाम क्षुत् नाम तद् बुभुक्षा इति अतः तत्र क्षुत् इति तु स्त्रीलिङ्गे भवति परन्तु तस्य
सम्बन्धः शक्यम् इत्यनेन वर्तते। शक्यं च अनेन श्वमांसादिभिरपि नाम श्वमांसादिभिरपि तत्र कस्मिंश्चित् प्रसङ्गे इदं वाक्यं प्रयुक्तं, परन्तु तत्र शक्या क्षुत् प्रतिहन्तुम् इति नोक्तं। किमुक्तं? शक्यं क्षुत् प्रतिहन्तुम् इत्युक्तं। तर्हि तत्रापि पदसंस्कारपक्षमादाय तदेव लिङ्गविशेषस्य अविवक्षया तत्र विशेषणे सामान्य नपुंसकमिति आश्रित्य शक्यम् इति लिङ्गत्वेन व्यवहारः कृतः वर्तते। यद्यपि क्षुत् इति तु स्त्रीलिङ्गे वर्तते, अतः भाष्ये अपि तादृशाः प्रयोगाः दृश्यमानाः वर्तन्ते। अतः तादृशान् प्रयोगान् आदाय वयं प्रकृतेऽपि दृढं भक्तिः यस्य सः इत्यत्रापि सामान्य नपुंसकत्वं पदसंस्कारपक्षे तत्र लिङ्गविशेषस्य अविवक्षितत्वात् नपुंसकत्वम् एव पुरस्कृत्य दृढभक्तिः इति प्रयोगस्य सिद्धिं कर्तुं शक्नुमः इति तत्र युक्त्या प्रतिपाद्यते। अतः प्रकृते अप्रियादिषु इति निषेधप्रसङ्गः एव नास्ति। कुतः? पुंवद्भावस्य अप्रवृत्तेः। पुंवद्भावस्तु स्त्रियाः एव क्रियते, स्त्रीलिङ्गे विद्यमानस्य शब्दस्य एव क्रियते। प्रकृते सामान्य नपुंसकत्वम् इति नियमं पुरस्कृत्य यदि प्रागेव तत्र नपुंसकलिङ्गस्थः शब्दः दृढमिति स्वीकृतः, तर्हि तु पुंवत्वस्य तत्र प्राप्तिरेव नास्ति। तर्हि निषेधः अपि तत्र न शङ्कनीयः इति। अतः दृढभक्तिः इति प्रयोगः सिद्ध्यति इत्यर्थः। ततः कथयति अग्रे, नन्वेवं सति नाम एवं यदि दृढभक्तिः भवद्भिः साध्यते तर्हि प्रियादिषु भक्तिशब्दपाठः व्यर्थः खलु स्यात्। तर्हि भक्तिशब्दपाठस्य, भक्ति इति शब्दस्य तत्र पाठस्य किं प्रयोजनं वर्तते? यदि तत्र अस्य प्रवृत्तिरेव न स्यात्, नाम दृढ विषये तत्र नाम भक्ति विषये भक्तिशब्दपरतः यदि पुंवद्भाव प्रसङ्गः एव नास्ति क्वापि, तर्हि भक्तिशब्दपाठस्य किं प्रयोजनं भोः इत्यत आह। किम आह? स्त्रीत्वविवक्षायां त्विति, स्त्रीत्वविवक्षायां तु दृढा भक्तिः इति। नाम पदसंस्कार पक्षे तदेव कथयति न वाक्यसंस्कार पक्षे विशेष्यानुसारेण स्त्रीत्वप्रतीतेः नियमात् इति भावः खलु। तर्हि यदा तु तत्र लिङ्गविशेषस्य विवक्षा भवति, विशेषणपदे लिङ्गविशेषस्य विवक्षा भवति यदा, तदा नाम तदेव लिङ्गविशेषस्य विवक्षा अथवा अविवक्षा सः सर्वोऽपि पदसंस्कारविषयः, वाक्यसंस्कारविषयः, प्रयोगमनुसृत्य तत् प्रवर्तते। वयं यद्यपि स्वतन्त्राः सन्तः यत्र कुत्रापि तादृशीं व्यवस्थां कृत्वा तादृशान् प्रयोगान् निर्मातुं शक्नुयाम इति तु तत्र किञ्चित् शिष्टप्रयोगसरणीः अपि अस्माभिः अवलम्बनीया भवति, अन्यथा तत्र अनिष्टता अपि प्रतिप्रसूयेत। अतः किं कथयति, यदा तु तदेव तादृशलिङ्गविशेषस्य विवक्षा यदा तु भवति तदा यथा विशेष्यस्य भक्तिः इत्यस्य तत्र लिङ्गं भवति तद्वदेव तत्र विशेषणस्यापि लिङ्गं स्वीक्रियते। अतः दृढा भक्तिः यस्य सः दृढा भक्तिः इत्यपि तत्र भवति। अतः तत्र दृढा इत्यत्र स्त्रियाः पुंवदित्यनेन पुंवद्भावस्य प्राप्तिः भवति, परन्तु तेनैव सूत्रेण तस्मिन्नेव सूत्रे विद्यमानेन अप्रियादिषु इत्यनेन तत्र निषेधः उच्यते। अतः दृढा भक्तिः इत्यपि प्रयोगः भवति इत्यर्थः। एवं खलु। तर्हि एतावत्पर्यन्तं वस्तुतः अधुना इदानीम् आगत्य स्त्रियाः पुंवद्भाषितपुंसकादनु
इत्यस्य प्रपञ्चम् एतावत्पर्यन्तं भवति। तर्हि अस्माभिः त्रिचतुर्षु पाठेषु तत्र स्त्रियः पुंवदभाषते इत्यस्य सूत्रस्य व्याख्यानम् एतावता पठितं निषेधसहितम्। तस्य सम्बन्धः तु तत्र अग्रेपि अनुक्रान्तः भविष्यति, अग्रिमेषु सूत्रेषु अपि, यतः केचन निषेधाः अग्रे इतोपि वक्ष्यन्ते पुंवदभावस्य। कश्चन निषेधस्तु सूत्रे एव अस्ति, अप्रिया अपूर्णी प्रियादिषु इति। अन्येपि निषेधः अग्रे वक्ष्यन्ते, परन्तु सद्यः इदानीम् अग्रे तत्र पुंवदभावविधायकम् एव अन्यत् एकं सूत्रम् उच्यमानं वर्तते। साक्षात् यत् सूत्रम् अधुना अस्माभिः पठितं तस्मात् सूत्रात् अग्रिममेव सूत्रं भवति। तत्र तत् सूत्रं भवति तसिलादिष्वा कृत्वसुचः इति। तत्र पदच्छेदः इत्थं ज्ञातव्यः। तसिलादिषु इति सप्तमी विभक्तेः बहुवचनान्तम् आकृत्वसुचः। तत्र आ इति अव्ययपदं भवति, कृत्वसुचः इति पंचमी विभक्तेः एकवचनं भवति। आङः योगे तत्र पंचमी विभक्तिः तत्र भवति इति कर्मप्रवचनीय प्रकरणे तत्र आङ् मर्यादावचने इत्यादि सर्वम् अस्माभिः विभक्ति प्रकरणे तत्र प्रपञ्चितम् अस्ति। अतः आङः योगे अत्र कृत्वसुचः इति पंचमी श्रूयमाणा वर्तते। कृत्वसुच इति शब्दः तत्र चकारान्तः वर्तते। तसिलादिषु, तसिल् आदिः येषान्ते तसिलादयः, तेषु तसिलादिषु इति। अत्र स्त्रियाः पुंवदित्यनुवर्तते। नाम स्त्रियाः पुंवदभाषितपुंसकादनौ स्त्रियामपूर्णीप्रियादिषु इति सूत्रस्य समग्रस्यापि अनुवर्तनं वर्तते। व्याख्याता कथयति आकृत्वसुचः इति आङ् अभिविध्यर्थकः। आङ् मर्यादाभिविध्योः इत्यादिषु अस्माभिः आङः मर्यादायाम् अभिविधौ च तत्र तत्र व्यवस्थाः दृष्टाः वर्तन्ते। अतः कः अर्थः? तम् अभिव्याप्य इति अर्थः आयाति। तदाह सूत्रार्थम् आह। सूत्रार्थः कः उक्तः इति चेत् तसिलादिषु कृत्वसुजन्तेषु इति। मूले किमुक्तं? तसिलादिषु कृत्वसुजन्तेषु। कृत्वसुच अन्ते येषां, केषां? तसिलादीनां। तेषु कृत्वसुजन्तेषु परेषु स्त्रियाः पुंवत् स्यात्। स्त्रीलिङ्गे विद्यमानस्य पुंवदभावो भवति इति। अपि च सः विषयः अत्र तदेव भाषपुंसकाद् अनौ स्त्रियामपूर्णीं प्रियादिषु इति सर्वमपि अत्र यदि क्वचित् प्रयोगे तथा स्थितिः लभ्यते तर्हि तस्य प्रवृत्तिः ज्ञातव्या। एवं खलु? इदानीं तसिलादयः के अष्टाध्याय्यां कुतः आरभ्य क्व यावत् अन्तर्भवन्ति इति एष विषयः बुद्धौ अस्माभिः सम्यक् सूक्ष्मतया ज्ञातव्यः। तदा एव अग्रिमः विषयः स्फुटतां याति। कथयति पञ्चम्यास्तसिल् इत्यारभ्य संख्यायाः क्रियाभ्यावृत्तिगणने कृत्वसुच इत्येतत् सूत्रपर्यन्तविहितेषु इत्यर्थः। तर्हि इदं क्षेत्रम् अष्टाध्याय्यां क्व अन्तर्भवति इति चेत् तत्र पञ्चमाध्यायस्य तृतीयपादस्य सप्तमं सूत्रं भवति। इदं सर्वं ध्यानेन बुद्धौ स्थापनीयम्।
नाम किं किं सूत्रं क्व क्व वर्तते इति। तसिलादयः कृत्वसुचः नाम तसिल प्रत्ययादारभ्य कृत्वसुच प्रत्यय विधानं यावत् किं क्षेत्रम् अष्टाध्याय्याः अन्तर्भवति इति। तर्हि पश्यन्तु, पञ्चमाध्यायस्य तृतीयः पादः वर्तते, सप्तमं च सूत्रं वर्तते पञ्चम्यास्तसिल् इति। तर्हि तत्सूत्रादारभ्य कथयति इत्यारभ्य तत्र कृत्वसुच प्रत्ययविधायकं सूत्रं भवति संख्यायाः क्रियाभ्यः वृत्तिगणने कृत्वसुच इति। तच्च पञ्चमाध्यायस्य चतुर्थपादस्य सप्तदशं सूत्रं भवति। तद्बुद्धौ स्थापनीयम्। तर्हि अस्माभिः ज्ञातं पञ्चमाध्यायस्य तृतीयपादस्य सप्तमात् सूत्रात् पञ्चम्यास्तसिल् इत्यतः आरभ्य पञ्चमाध्यायस्य चतुर्थपादस्य सप्तदशं सूत्रं यावत् संख्यायाः क्रियाभ्यः वृत्तिगणने कृत्वसुच इति सूत्रं यावत् तत्र तसिलादयः अत्र विवक्षिताः वर्तन्ते इति कथयति। इति एतत्पर्यन्त सूत्र विहितेषु इत्यर्थः। एतैः के विधीयन्ते? एतैः प्रत्ययाः विधीयन्ते। अतः तादृश प्रत्ययान्तेषु परतः तादृश प्रत्ययेषु परतः खलु स्त्रियाः पुंवद्भावः भवति इति। तत्तु उदाहरणे विशिष्य स्पष्टः भविष्यति विषयः। कथयति उत्तरपदपरकत्वाभावात् स्त्रियाः पुंवदिति अप्राप्तौ वचनम् इदम् खलु। नाम प्रकृते उत्तरपदपरकत्वस्य विषयः न उक्तः वर्तते। प्रकृते एषु नाम तसिलादिषु आकृत्वसूचः नाम तत्र प्रत्ययाः एव तत्र उक्ताः। नाम एते प्रत्ययाः यदा कस्माच्चित् शब्दात् परे भवन्ति, प्रत्ययानां तसिल् इत्यादीनां प्रत्ययानां तु पदत्वं न भवति खलु। तत्र उदाहरणाय बहुत्र इति प्रयोगः वर्तते। तर्हि तत्र साधयिष्यते अस्माभिः। तत्र बह्वी इति शब्दात् त्रल् प्रत्ययः विधीयते। तर्हि तस्मिन् त्रल् प्रत्यये परतः बह्वी इत्यस्य पुंवद्भावेन बहु इति लभ्यते, बहुत्र इति रूपं साध्यते। तादृश प्रयोगाः अस्माभिः अचिरेण साधयिष्यन्ते। परन्तु ततः परम् अत्र कश्चन सैद्धान्तिकः पक्षः विचारणीयः वर्तते। तत्र किं कथयति इति चेत् नाम गतसूत्रेण किमर्थं न पुंवद्भावः प्राप्यते इति चेत् गतसूत्राय तु उत्तरपदपरकत्वम् अपेक्षितम्। एतेन सूत्रेण किमुच्यमानं वर्तते? तसिलादिषु केवल प्रत्ययेषु परेषु अपि केवलेषु प्रत्ययेषु परेषु अपि पुंवद्भावः भवतु। स च पुंवद्भावः स्त्रियाः पुंवदित्यनेन नोक्तः। स्त्रियाः पुंवदित्यस्य कृते तु उत्तरपदं किञ्चन अपेक्षितं स्त्रीलिङ्गस्थम्। यथा अस्माभिः रूपवद्भार्यः चित्रगुः इत्यत्र इत्यादिषु दृष्टमेव। अतः प्रकृते तु प्रकृते तु कस्माच्चित् शब्दात् परः कश्चन प्रत्ययः भवति। स च प्रत्ययः पञ्चम्यास्तसिल् इत्यतः आरभ्य कृत्वसुच इति प्रत्ययविधानाभ्यन्तरे अष्टाध्याय्यां यावन्तः प्रत्ययाः पठिताः वर्तन्ते। तेषु प्रत्ययेषु कश्चन प्रत्ययः सः भवति। अतः तादृशप्रत्यये परतः तु पुंवद्भावः स्त्रियाः पुंवद् इत्यनेन न भवति। अतः अप्राप्तौ इदं वचनम्। अतः पुंवद्भावस्य अप्राप्ति पठितेन स्त्रियाः पुंवद् इत्यनेन अप्राप्तिः वर्तते इति कृत्वा इदं तसिलादिष्वा कृत्वसुचः इदं वचनम् आरभ्यते इत्यर्थः। इदानीम् अग्रिमः विचारः पठनीयः वर्तते। ततः पूर्वं पुनः अपि बुद्धौ दृढं स्थापयन्तु यत् पञ्चम्यास्तसिल् नाम तसिल् प्रत्ययतः कृत्वसुचं यावत् अष्टाध्याय्यां कः भागः। यतः तस्य क्षेत्रस्य मनसि स्थितिं विना अग्रिमः विचारः अवगन्तुं न शक्यते।
अतः पुनः वदामि 537 इत्यतः आरभ्य 5417 अर्थात पंचमाध्याय से तृतीय पाद से सप्तम सूत्रादारभ्य पंचमाध्याय से चतुर्थ पादस्य सप्तदशं सूत्रं यावत् तत्र तसिलतः आरभ्य कृतसूचो प्रत्ययाः सन्ति ये च एतेन सूत्रेण उच्यमानाः वर्तन्ते। अग्रे कथयति किम् ननु तिल्थ्यंशसाम् कृत्वसूचः परत्रैव पाठात् तसिलादिषु अनन्तर्भावात् तेषु परेषु वृकतिः अजथ्या बहुशः इत्यत्र पुंवत्वं न स्यात् इति अव्याप्तिः। पश्यन्तु पंक्तेः अर्थं करोमि। आदौ किमुक्तम् तिल्थ्यंशसाम् नाम तिल् कश्चन प्रत्ययः वर्तते, थ्यन् कश्चन प्रत्ययः वर्तते, शश्च कश्चन प्रत्ययः वर्तते। ते प्रत्ययाः तसिलादिषु नान्तर्भवन्ति। तसिलादयः अस्माभिः के प्रकृते परिगणिताः? तसिलतः आरभ्य 537 तः आरभ्य कृतसूचं यावत् 5317 यावत् तेषु नान्तर्भवन्ति। पश्यन्तु तिल् प्रत्यय विधायकं सूत्रम् अस्ति ऋकज्येष्ठाभ्यां तिल्तातिलौ चच्छन्दसि इति। तत्सूत्रं पंचमाध्यायस्य चतुर्थपादस्य 41 सूत्रं वर्तते। अतः तसिलादिभ्यः परे सः वर्तते। अस्माभिः तसिलादयः 5417 यावदेव परिगणिताः। तर्हि कुतः? यतः कृत्वसूचविधायकं सूत्रं तत्र सप्तदशं वर्तते चतुर्थपादे। इदं तु सूत्रम् 41 वर्तते। किं? तिल् प्रत्यय विधायकम्। अन्यः प्रत्ययः कः उक्तः? थ्यन्। तिल्थ्यन् शसान्। थ्यन् इति सूत्र प्रत्यय विधायकं सूत्रं भवति अजाविभ्यां थ्यन्। तदपि तत्र तदपि तसिलादिषु नान्तर्भवति। तत्तु तसिलादयः यतः आरब्धाः ततः पूर्वमेव वर्तते। पश्यन्तु तसिलादयः कुतः आरब्धाः? 537 तः पंचम्यास्तसिल् इति। परन्तु अजाविभ्यां थ्यन् इति कुत्र वर्तते? तत्तु पंचमाध्यायस्य प्रथमपादस्य 8मं सूत्रं वर्तते। अतः तसिलादिषु तस्य अन्तर्भावः नास्ति। अपि च शसाम् शस् अपि कश्चन प्रत्ययः सोऽपि तसिलादिषु नान्तर्भवति। कुतः? तत्केन सूत्रेण विधीयते? बह्वल्पार्थात् छस्कारकादन्यतरस्याम् इति। अतः तच्च पंचमाध्यायस्य चतुर्थपादस्य 42 सूत्रं भवति। अस्माभिः तु तसिलादयः चतुर्थपादस्य पंचमाध्यायस्य चतुर्थपादस्य 17 यावदेव परिगणिताः सूत्रे। अतः तस्यापि तत्र तसिलादिषु अन्तर्भावः न भवति। नाम अभिप्रायः एषः। पश्यन्तु कथम् आरब्धवान् पङ्क्तिं। ननु तिल्थ्यन् शसाम् नाम एते त्रयोऽपि प्रत्ययाः कृत्वसूचः परत्रैव पाठात् तसिलादिषु अनन्तर्भावात् तेषु परेषु नाम तेषु परेषु स्थितेषु प्रकृते एकः भ्रमः व्याख्यातुः एकः भ्रमः अत्र गृहीतः। सः कः भ्रमः? किं कथयति सः? तिल्थ्यन् शसां कृत्वसूचः परत्र एव पाठात्। परत्र पाठः तु केवलयोः द्वयोः वर्तते। कयोः? तिल्शसोः। अवधानेन पश्यन्तु। नाम तसिलादयः ये सन्ति तेभ्यः परत्र तु पाठः केवलस्य तिल् प्रत्ययस्य अपि च केवलस्य शस् प्रत्ययस्य वर्तते। कुतः? यतः पश्यन्तु अवधानेन 5417 एतावत्पर्यन्तम् अस्ति खलु। तसिलादयः एतावत्पर्यन्तं सन्ति खलु। तत्र तिल् प्रत्ययविधायकं सूत्रं यद् वर्तते वृकज्येष्ठाभ्यां तिल्तादिलौ चच्छन्दसि इति 41 सूत्रं वर्तते। अतः इदं परतः वक्तुं शक्यते।
अपि च शस् प्रत्यय विधायकम् बह्वल्पार्थात् चस्कारकादन्यतरस्याम् इदं द्विचत्वारिंशं सूत्रं वर्तते। अतः इदमपि परतः वक्तुं शक्यते। अजाविभ्यां थ्यन् इति तु पूर्वतः इति वक्तव्यम्। कुतः? यतः तत्तु पञ्चमाध्यायस्य प्रथमपादस्य अष्टमं सूत्रं भवति, एवं खलु? अतः तत्तु पूर्वतः एव भवति इति तत्र सर्वथा किं त्रयाणामपि एतेषां केषां तिल्थ्यन् शसां सर्वथा नाम सर्वेषामपि परत्वं नास्ति। परत्र इमे न सन्ति। तेषु थ्यन् प्रत्यय विधायकं सूत्रं पूर्वतः वर्तते। अतः तद्विषये पार्थक्येन वक्तव्यं वस्तुतः व्याख्यात्रा भवतु। अतः तत्र अवधानं कुर्वन्तु। इदं च अवधानं सम्यक् अष्टाध्याय्यां तत्तत् प्रत्ययविधायकं सूत्रं क्व वर्तते सम्यक् बुद्धौ संस्थाप्य एव वयं भवन्तः अत्र व्याख्यातुः एतां न्यूनतां गृहीतुं शक्नुमः। अस्तु, न्यूनता अस्ति चेदपि अस्माभिः स्पष्टीकृत्य तत्र प्रवर्तनीयं भवतु। तर्हि अस्तु, परत्र वा भवतु पूर्वत्र वा भवतु, परन्तु तसिलादिषु तु नान्तर्भवन्ति। के एते? के तिल्थ्यन् शसः। तर्हि किं तेन किं? यदि नान्तर्भवन्ति तर्हि तेषु परेषु वृकतिः इत्यत्र वृकी शब्दात् परे तिल् प्रत्ययः भवति। तिल् प्रत्यये परतः वृकी इत्यस्य पुंवद्भावः दृश्यते, वृकतिः इति। तर्हि कथं तस्य पुंवद्भावः? यदि तसिलादिषु एव तिल् प्रत्ययस्य अन्तर्भावः नास्ति। एवमेव अजथ्या प्रकृते अजा इति स्त्रीलिङ्गात् शब्दात् परः थ्यन् इति प्रत्ययः भवति। ततः थ्यनः थ्य अवशिष्यते, टाबन्तत्वात् थ्या इति भवति। तर्हि प्रकृते अपि थ्यन् इति प्रत्ययः यदि तसिलादिषु नान्तर्भूतः तर्हि कथम् अजा इत्यस्य पुंवद्भावेन अज इति तत्र श्रूयते, अजथ्या इति। एवमेव बह्वी शब्दात् परः शस् इति प्रत्ययः भवति। तर्हि सः शस् इति प्रत्ययः बह्वल्पार्थात् छस्कारकादन्यत्रस्याम् इत्यनेन यः विहितः, सः यदि तसिलादिषु तस्य अन्तर्भाव एव नास्ति तर्हि कथं बह्वी इत्यस्य बहु इति पुंवत्वेन तत्र श्रवणं जायमानं वर्तते? कुतः? यतः एते तत्र तसिलादिषु नान्तर्भवन्ति। तदेव कथयति, नाम पूर्वपक्षः एषः उपस्थाप्यमानः वर्तते। तेषु परेषु नाम एतेषु तिल्थ्यंशस्सु क्रमशः वृकतिः अजथ्या बहुशः इत्यत्र पुंवत्वं न स्यात् इति अव्याप्तिः। नाम लक्षणं यदुक्तं तस्य प्रकृते अव्याप्तिः जायमाना वर्तते। इष्टस्थले अप्रवृत्तिः अव्याप्तिः इति व्याख्यात्र अग्रे वक्ष्यते। नाम एषु स्थलेषु अपि पुंवद्भावः इष्टः वर्तते, परन्तु एते त्रयोऽपि प्रत्ययाः तत्र तसिलादिषु नान्तर्भवन्ति। अतः पुंवद्भावस्य अव्याप्तिः जायमाना वर्तते। स च कश्चन दोषः, अव्याप्तिदोषः। तस्य परिहारः करिष्यते, परन्तु अयम् अव्याप्तिदोषः कथम् उत्पन्नः वर्तते तं दोषं वयं बुद्धौ स्थापयामः। अस्तु, अयं तु अव्याप्तिदोषः। कश्चन अतिव्याप्तिदोषोऽपि वर्तते। स च अतिव्याप्तिदोषः कथं? तदर्थम् अग्रे पठनीयम्। किं कथयति? ईषद समाप्तौ कल्पब्देश्य देशीयरः इति देश्यस्य षष्ठ्या रूप्य च इति रूप्यस्य च तसिलादिषु अन्तर्भावात् तयोः परतः पट्वीदेश्या इत्यत्र च शुभ्रारूप्य इत्यत्र च पुंवत्वं स्यात् इति अव्याप्तिरिति इत्यत आह। अग्रे समाधानं तु वक्ष्यते, परन्तु कथम् अव्याप्तिः तद् अवगतं वा? तद् एवम् अवगन्तव्यं। पश्यन्तु, प्रयोगः अस्ति किं? पट्वीदेश्या अपि च शुभ्रारूप्या इत्यनयोः प्रयोगयोः देश्य इति प्रत्ययः, पट्वीदेश्या इत्यत्र पट्वी शब्दात् देश्य इति प्रत्ययः
विधीयते केन ईषदा समाप्तौ कल्पब्देश्य देशीयरः अपि च शुभ्रारूप्या प्रकृते च रूप्य इति प्रत्ययः विधीयते केन षष्ठ्या रूप्य च इत्यनेन तद् प्रत्ययद्वयम् अपि तसिलादिषु अन्तर्भवति कथम् अन्तर्भवति इत्येतत् पश्यन्तु देश्य प्रत्ययः केन विधीयते ईषदा समाप्तौ कल्पब्देश्य देशीयरः तदष्टाध्याय्यां कुत्र वर्तते इत्येतत् पञ्चमाध्यायस्य तृतीयपादस्य सप्तषष्ट्युत्तरं तत् सूत्रं भवति सप्तषष्टितमं तत् सूत्रं भवति पञ्चमाध्यायस्य तृतीयपादस्य 67th तत् सूत्रं भवति तत्तु तसिलादिषु अन्तर्भवत्येव खलु यतः 531 तः आरभ्य 5417 यावत् तसिलादयः वर्तन्ते अतः तस्मिन् तेषु एव तत्र इदम् अन्तर्भवति देश्य प्रत्ययविधायकम् ईषदा समाप्तौ कल्पब्देश्य देशीयरः इति सूत्रं तत्र अन्तर्भवति एवं खलु एवमेव षष्ठ्या रूप्य च इति रूप्य प्रत्ययविधायकं सूत्रम् अपि पञ्चमाध्यायस्य तृतीयपादस्य 54 सूत्रं वर्तते तदपि अन्तर्भवति कुतः 537 तः तसिलादयः आरब्धाः 5417 यावत् अतः 5354 इति षष्ठ्या रूप्य च इति तत्र अन्तर्भवत्येव तर्हि एतत् प्रत्ययद्वयपरतः अपि तसिलादिष्वा कृत्वसुचः इत्यनेन पुंवदभावः प्राप्यते क्व पट्वीदेश्या इत्यत्र तत्र च पुंवदभावः नापेक्षितः कुतः प्रयोगः पट्वीदेश्या इत्येव श्रूयते पटुदेश्या इति न श्रूयते अतः तत्र पुंवदभावः प्राप्यमाणः वर्तते एवमेव शुभ्रारूप्या प्रकृतेऽपि पुंवदभावः एतेन प्राप्यमाणः वर्तते परन्तु पुंवदभावः नापेक्षितः कुतः पुंवदभावयुक्तः प्रयोगः असाधुः शुभ्रारूप्या इत्येव प्रयोगः तत्र पुंवदभावरहितः अपेक्षितः अतः तत्र पुंवदभावस्य प्रवृत्त्या अतिव्याप्तिः लक्षणस्य जायमाना वर्तते अनिष्टस्थले प्रवृत्तिः अतिव्याप्तिः इति कथयिष्यति तर्हि प्रकृतप्रयोगेषु प्रयोगयोः तत्र पुंवदभावः नापेक्षितः परन्तु प्राप्तिः जायमाना वर्तते तसिलादिष्वा कृत्वसुचः इत्यनेन अतः अतिव्याप्तिः जायमाना वर्तते तर्हि कथं कथम् अव्याप्तिः जायते कथं कथं च अव्याप्तिः जायते इति एष विषयः अस्माभिः प्रकृते विस्तरेण चर्चितः परन्तु तस्याः अव्याप्तेः तस्याश्च अतिव्याप्तेः परिहारस्तु इदानीम् अस्माभिः ज्ञातव्यः वर्तते अतः इत्यत आह किम आह परिगणनं कर्तव्यम् इति मूले उक्तम् परिगणनं कर्तव्यम् भोः तसिलादिषु विद्यन्ते ये प्रत्ययाः अपि च तसिलादिभ्यः बहिर्भूताः सन्ति ये च प्रत्ययाः तेषां प्रत्ययानां सम्यक् प्रयोगान् दृष्ट्वा परिगणनं कर्तव्यम् एते एव प्रत्ययाः यदा परतः भवन्ति तसिलादिषु अन्तर्भूताः तसिलादिभ्यः बहिर्भूताश्च तर्हि तेषु प्रत्ययेषु परत एव तत्र पुंवदभावः भवति इति वक्तव्यम् इत्यर्थः एवं खलु तर्हि परिगणनं कथं क्रियते ततः पूर्वं किमपि कथयति अव्याप्ति अतिव्याप्ति परिहाराय नाम परिगणनं कर्तव्यं तेन अव्याप्तिदोषः अतिव्याप्तिदोषश्च यथा परिहृतः स्यात् तदर्थं परिगणनं कर्तव्यमेव एवं खलु तर्हि तत्र कथयति अव्याप्तिः नाम का इष्टस्थले अप्रवृत्तिः अव्याप्तिः यथा वृकतिः अजथ्या बहुशः
इत्यत्र प्रवृत्तिः न जायमाना अस्ति इति कृत्वा अव्याप्तिः वर्तते। कस्य प्रवृत्तिः? लक्षणस्य प्रवृत्तिः। लक्षणं किं? तसिलादिष्वा कृत्वसूचः इति। इत्यस्य प्रवृत्तिः न जायमाना वर्तते इति कृत्वा अव्याप्तिः। स च दोषः। अग्रे कथयति, अतिव्याप्तेः लक्षणं कथयति। अनिष्टस्थले प्रवृत्तिः अतिव्याप्तिः। अनिष्टस्थले तस्य प्रवृत्तिः जायमाना अस्ति इति कृत्वा अतिव्याप्तिः जायमाना वर्तते। अनिष्टस्थलं किम्? पट्वी विचारितमेव अस्माभिः। पट्वी देश्या शुभ्रा देश्या, नाम अत्र पुंवद्भावः अनिष्टः नापेक्षितः इति, परन्तु प्राप्तिः जायमाना वर्तते इति कृत्वा अतिव्याप्तिः सा। एवञ्च तस्य परिहारः कर्तव्यः। परिहारः कथं भविष्यति? परिगणनेन भविष्यति। तर्हि नाम तस्लादिषु विद्यमानाः तद्बहिर्भूताश्च विद्यमानाः ते प्रत्ययाः एव परिगणनीयाः, येषु परतः तत्र वाङ्मये पुंवद्भावः दृश्यते। तर्हि इदानीं परिगणनं कः कुर्यात्? कः सः तावान् समर्थः यस्य समग्रम् अपि वाङ्मयं पुरतः वर्तते, वैदिकं वा लौकिकं वा, यश्च एवं द्रष्टुं शक्नोति योगबलेन। आम्, येषु प्रत्ययेषु परतः एव तत्र वाङ्मये विद्यमानानां प्रयोगाणाम् अथवा वाङ्मये विद्यमानेषु प्रयोगेषु तत्र पुंवद्भावः दृश्यमानः वर्तते। सूत्रकारेण तु इंगितं कृतम्। अयं सूत्रकारस्य अभावः इति न वक्तव्यः। तेन तु इंगितं कृतं, भोः एवं रीत्या येषु प्रत्ययेषु परतः तत्र पुंवद्भावः वक्तव्यः। तत्र इतोपि तथा अनुसन्धानं कर्तुं कः समर्थः इति चेत् सोऽपि तत्रापि ऋषिः एव समर्थः। अतः ऋषेः वार्तिकवचनानि तत्र आदाय वयम् अग्रे प्रवर्तनां करिष्यामः। अतः वार्तिकैः तत्र परिगणनं क्रियते। तानि च वार्तिकानि भाष्ये उपलभ्यन्ते। अतः तेषां वार्तिकानामेव प्रकृते विषये उच्यते। तानि वार्तिकानि एव तत्र परिगणनं करिष्यन्ति इति। तर्हि तत्र इदानीं वार्तिकैः यत् परिगणनं करिष्यते तत् परिगणनं तसिलादिषु विद्यमानेषु प्रत्ययेषु अपि करिष्यते, विद्यमानानां प्रत्ययानाम् अपि करिष्यते, तसिलादि बहिर्भूतानां प्रत्ययानाम् अपि परिगणनं करिष्यते इत्यर्थः। एवं किल? भवतु। तर्हि तत्र आद्यं वार्तिकं वर्तते किम्? त्रतसौ इति कथयति। किं कथयति? परिगणनप्रकारमाः त्रतसावित्यादिना। पश्यन्तु कति वार्तिकानि पठितानि। त्रतसौ, तरप्तमपौ, चरट् जातीयरौ, कल्पब्देशीयरौ, रूप्यपाशपौ, ततः थाल्, ततः तिल्थ्यनौ। पश्यन्तु, अत्र 1 2 3 4 5 6 7 वार्तिकानि पठितानि। येषु वार्तिकेषु किमपि नास्ति, प्रत्ययाः एव सन्ति। परन्तु ते के तसिलादिषु सन्ति, के च बहिर्भूताः सन्ति इति एकवारम् अस्माभिः तत्तत् वार्तिकेन निर्दिष्टस्य तत्तत् प्रत्ययस्य तत्तत् प्रदेशः अष्टाध्याय्यां द्रष्टव्यः। किमुक्तं? तरप्तमपौ इत्युक्तं। तर्हि तत्प्रकृते तरप् इति उक्तः केन विधीयते? द्विवचनविभज्योपपदे तरबीयसुनौ। अस्तु, क्व अस्ति अष्टाध्याय्यां? पञ्चमाध्यायस्य तृतीयपादस्य 57 सूत्रं तद्भवति। किं तसिलादिषु अन्तर्भवति? आम्, सत्यं, तसिलादिषु अन्तर्भवति। कुतः? तसिलादयः 5 3 7 तः 5 4 17 यावत् भवन्ति। एतत्तु 5 3 57 अस्ति। अतः तरप् इति तत्र अन्तर्भवति। अतः तस्य परिगणनं कृतं तसिलादिषु अन्तर्भूतस्य। अपि च कस्य कृतं? तमप् इत्यस्य परिगणनं कृतम्। अस्तु, तमप् केन विधीयते? अतिशायने तमभिष्ठनौ। किम् अयं तमप् तसिलादिषु अन्तर्भवति? सत्यम्, अयमपि तसिलादिषु अन्तर्भवति। कुतः? पञ्चम्यास्तसिल् इत्यतः, अपि च कृत्वसु च आभ्यन्तरे अस्य स्थितिः वर्तते इति कृत्वा।
अस्तु इदं प्रथमवार्तिकस्य अस्माभिः स्थितिः दृष्टा परिगणनं दृष्टम् अस्तु अग्रे किमुक्तं चरट् जातीयरौ नाम चरट् अपि च जातीयर इत्यपि प्रत्ययः तत्र ग्राह्यः पश्यामः चरट् इति प्रत्ययः केन सूत्रेण विधीयते भूतपूर्वे चरट् इत्यनेन सूत्रेण विधीयते किं तर्हि सः चरट् तस्लादिषु अन्तर्भवति इति चेत् भवति कुतः इति चेत् पञ्चमाध्यायस्य तृतीयपादस्य 53 तत्सूत्रं भवति अतः तस्लादिषु तस्य अन्तर्भावः अस्ति अस्तु अग्रे कः प्रत्ययः उक्तः इति चेत् जातीयर् इत्युक्तः किं जातीयर् तस्लादिषु अन्तर्भवति आम् भवति कुतः केन सूत्रेण विधीयते जातीयर् प्रकारवचने जातीयर् इत्यनेन विधीयते अष्टाध्याय्यां क्व तत् सूत्रं वर्तते इति चेत् पञ्चमाध्यायस्य तृतीयाध्यायस्य ऊनसप्ततितमं सूत्रं तद् भवति 69th अतः तत्तु तस्लादिषु अन्तर्भवत्येव अतः तस्यापि प्रकृते परिगणनं कृतम् आम् अग्रे किं वार्तिकमस्ति कल्पब्देश्यदेशीयरौ इति वार्तिकमस्ति अस्तु तत्र कल्पप अपि च देशीयर इति विधायकं सूत्रं किम् इति चेत् ईषदा समाप्तौ कल्पब्देश्यदेशीयरौ इत्यनेन सूत्रेण कल्पप इति प्रत्ययोऽपि विधीयते देशीयर् इत्यपि प्रत्ययः विधीयते एवं खलु तर्हि तत्र किम् इदं सूत्रं तत्र ईषदा समाप्तौ कल्पब्देश्यदेशीयरः इति सूत्रं किं तत्र तसिलादिषु अन्तर्भवति इति चेत् भवति यतः पञ्चमाध्यायस्य तृतीयाध्यायस्य सप्तषष्टितमं तत्सूत्रं भवति अतः तसिलादिषु अस्यापि परिगणनं कृतं परन्तु पश्यन्तु तत्र इदम् अवधानं कुर्वन्तु कल्पप् अपि च देशीयर् अनयोः एव परिगणनं कृतं तत्र देश्य इत्यस्य परिगणनं न कृतं तत् त्यक्तम् अत एव तत्र पट्विदेश्या इत्यत्र पुंवद्भावः न भवति अतः तद् बुद्धौ भवन्तः चिन्तयितुं शक्नुमः तत् परिगणनसामर्थ्यात् देश्य त्यक्तः कल्पप् अपि च देशीयर् इति द्वयमेव स्वीकृतं तत्र अस्तु अग्रिमं पश्यामः अग्रिममस्ति रूपप् पाशपौ इति तर्हि रूपप् प्रत्ययविधायकं सूत्रं किं प्रशंसायां रूपप् इति तत्र तत्सूत्रं क्व अन्तर्भवति इति चेत् प्रथमाध्यायस्य तृतीयपादस्य 66तमं तत्सूत्रं भवति तत्तु तसिलादिषु अन्तर्भवति अतः तसिलादिभ्यः तदपि स्वीकृतम् अपि च पाशप् सूत्रं केन सूत्रेण विधीयते पाशप् प्रत्ययः केन सूत्रेण विधीयते इति चेत् याप्ये पाशप् इत्यनेन सूत्रेण विधीयते तदष्टाध्याय्यां क्व अन्तर्भवति पञ्चमाध्यायस्य तृतीयपादस्य 47 तत्सूत्रं भवति इति चेत् तत्सूत्रमपि तसिलादिषु अन्तर्भवति अतः तसिलादिभ्यः तदपि स्वीकृतम् अग्रिमं परिगणनं किमस्ति थाल् इति प्रत्ययः केन सूत्रेण विधीयते प्रकारवचने थाल् इत्यनेन विधीयते तत्सूत्रं क्व अन्तर्भवति अष्टाध्याय्यां कुत्र अस्ति इति चेत् पञ्चमाध्यायस्य तृतीयपादस्य 23तमं सूत्रं तद्भवति तदपि तसिलादिषु अन्तर्भवति अतः तस्यापि परिगणनं कृतं तदपि स्वीकृतम् अग्रे किं पठितं तिल्थ्यनौ इति तर्हि तिल्थ्यनौ इत्यत्र तिल् प्रत्ययः अष्टाध्याय्यां कुत्र अन्तर्भवति इति चेत् पञ्चमाध्यायस्य चतुर्थपादस्य 41 सूत्रं तद् भवति तत् तसिलादिषु नान्तर्भवति कुतः यतः पञ्चमाध्यायस्य चतुर्थपादस्य 17 यावदेव तसिलादयः उक्ताः अतः तसिलादिभ्यः बहिर्भूतस्य तिल् इति प्रत्ययस्यापि तत्र अन्तर्भावः स्वीकृतः एवञ्च तत्र थ्यन् यः वर्तते तस्यापि परिगणनं कृतं थ्यन् प्रत्ययः कुत्र अन्तर्भवति इति चेत् पञ्चमाध्यायस्य प्रथमपादस्य 8मम् इदं सूत्रं भवति तत्तु तसिलादिभ्यः बहिर्भूतः कुतः यतः तसिलादयस्तु पञ्चमाध्यायस्य तृतीयपादस्य 7मात् सूत्रात् आरभ्यन्ते अतः तस्यापि तसिलादिभ्यः बहिर्भूतस्य प्रकृते तत्र
परिगणनं कृतम् इति। तर्हि तत्र एतेषां परिगणनं कृतम्। इदानीं भवन्तः तत्र एतां शङ्कां बुद्धौ स्थापयितुं शक्नुवन्ति यतः तत्र किम् इति चेत् पूर्वपक्ष उपस्थापनवेलायां तिल्थ्यन् शसाम् इति उक्तं नाम कृत्वसुचः नाम तसिलादिषु अन्तर्भावः न भवति इति परिगणनं कृतं। तर्हि तत्र शस् प्रत्ययः अपि पठितः, स च बह्वल्पार्थात् सस्कारकादन्यतरस्याम् इत्यनेन विधीयते, स च तसिलादिषु नान्तर्भवति। अतः तस्य तु परिगणनम् अत्र न दृश्यते एतैः वार्तिकैः कृतं। कैः? त्रतसौ तरप्तमपौ चरट् जातीयरौ कल्पब्देशीयरौ रूपपाशपौ थाल् तिल्थ्यनौ इति एतावता तस्मिन् परिगणने तु शस् इति प्रत्ययः न दृश्यते। अतः कथं तस्यापि तत्र परिगणने अन्तर्भावः कर्तव्यः तसिलादिषु बहिर्भूतस्यापि इति चेत् सत्यम् एतावता परिगणनं न क्रियते, परन्तु अग्रे करिष्यते। अग्रे शसि बह्वल्पार्थस्य पुंवद्भावो वक्तव्यः इति अग्रे वार्तिकम् आगमिष्यति। तद्वार्तिकपठनसमये तत्र तेन वार्तिकेन तस्य विशिष्टे कस्मिंश्चित् अर्थे तत्र परिगणनं करिष्यते। अतः तद् अग्रे आगमिष्यति। सद्यः तर्हि परिगणनसन्दर्भे अन्येपि प्रत्ययाः परिगणन विषये अग्रे आगमिष्यन्ति। सद्यः परिगणन विषये एतावत् परिगणनं बुद्धौ स्थापनीयम्, एवं खलु। अतः एतावत् पर्यन्तम् अस्माभिः ज्ञातं यत् तसिलादिष्वा कृत्वसुचः इत्यनेन सूत्रेण तत्र तसिलादिषु ये अन्तर्भवन्ति प्रत्ययाः ते सर्वेऽपि न गृह्यन्ते, तेषु कतिपये एव गृह्यन्ते। अपि च तसिलादिभ्यः बहिर्भूताः कतिपये च प्रत्ययाः प्रकृते गृह्यन्ते पुंवद्भावार्थम्। एतावता अस्माभिः परिगणनं ज्ञातम्। अतः इदानीं वयं येषु परिगणितेषु प्रत्ययेषु परतः उदाहरणानि पश्यामः, पुंवद्भावविधानं पश्यामः। सर्वत्र पुंवद्विधानं तसिलादिष्वा कृत्वसुचः इत्यनेन एव भविष्यति, परन्तु तत्र वार्तिकसहकारेण भविष्यति। वार्तिकानि यानि परिगणनपरकीयानि यानि वार्तिकानि पठितानि तानि वार्तिकानि आदाय तसिलादिष्वा कृत्वसुचः इत्यनेन तत्र पुंवद्भावः अस्माभिः द्रक्ष्यते। अस्तु, उदाहरणानि किम्? बह्विषु बहुत्र इतीमानि उदाहरणानि द्रष्टव्यानि। नाम बहुत्र इत्यस्य विग्रहः उच्यते अथवा तस्य अर्थः उच्यते। किं कथयति व्याख्याता? अधुना व्याख्यानं पश्यन्तु। बह्वीषु इत्यर्थे बह्वी शब्दात् सप्तम्यास्त्रल् इति त्रलि खलु बह्वीषु इत्यस्मिन् अर्थे। बह्वीषु इत्यत्र मूलप्रातिपदिकं किं? बह्वी इति। ततः त्रल् इति प्रत्ययः क्रियते। का स्थितिः लभ्यते? बह्वी त्रल्। त्रलः किम् अवशिष्यते? त्र। बह्वी त्र। तत्र त्रलि परतः त्रलः तत्र परिगणनं कृतमेव त्रतसौ इति। अतः त्र इत्यनेन त्रल् गृह्यते इत्यर्थः। अतः पुंवत्वे सति तत्र बह्वी इति इत्यस्य पुंवद्भावः भवति। पुंवत्वेन तत्र पुंलिङ्गस्य यत् प्रातिपदिकमस्ति तदेव श्रूयते बहु इति। अतः बह्विषु इति वक्तुं बहुत्र इति एवं रीत्या एव अस्माभिः त्रल् प्रत्ययान्ततया प्रयोगः कर्तव्यः। तत्र बह्वीत्र इति वक्तुं न शक्नुमः। तदेव कथयति पुंवत्वे ङीषो निवृत्तौ, नाम ङीषः निवृत्तिः भवति। यदा तस्य स्त्रीत्वमेव न स्थितं तर्हि कुतः पुंवत्वं, कुतः स्त्री स्फोरकः प्रत्ययोऽपि तत्र स्यात्। अतः बहुत्र इति रूपं भवति इत्यर्थः। एवं खलु। अग्रे बहुत्र इत्यस्य त्रल् प्रत्ययान्तस्य अव्ययत्वं भवति इति अव्ययप्रकरणे अस्माभिः पठितं वर्तते। अस्तु, तत्र पठ्यते। अस्तु, अग्रे अन्यः प्रयोगः बहुतः इति वर्तते। तत्र बह्वीभ्यः इति अर्थः वस्तुतः ज्ञातव्यः। यतः बहुत्र इत्यस्य बह्वीषु इति अर्थः
कृतः तद्वत् तत्र बहुतः इत्यस्य बह्वीभ्यः इति अर्थः ज्ञातव्यः। तत्र बह्वी इति शब्दात् पञ्चम्यास्तसिल् तद् कथयति पञ्चम्यास्तसिल् इति तत्र बह्वी शब्दात् तसिल् तसिल् इत्यस्यापि परिगणनं त्रतसौ इत्यत्र कृतः। तत्र तसिल् इत्यस्यैव एकदेशः नाम अनुबन्धविनिर्मुक्तस्य ग्रहणं कृतं वर्तते त्रतसौ इति वार्तिके। अतः तस् इति तत्र गृहीतः एव अस्ति। अतः प्रकृते बह्वी तस् इत्यवस्थायां बह्वी इत्यस्य पुंवद्भावः भवति खलु। अतः तत्र बह्वी तस् इत्यवस्थायां बह्वी इत्यस्य पुंवद्भावेन ङीषः निवृत्तिरिति भावः। अतः बहुतः इत्येव वयं तत्र वदामः। अतः बह्वीभ्यः इति वक्तुं बहुतः इत्येव वक्तव्यं, बह्वीतः इति तु न वक्तव्यम्। एवं गत उदाहरणे बह्वीषु इति वक्तुं तत्र प्रत्ययान्तः प्रयोगः बहुत्र इत्येव कर्तव्यं, बह्वीत्र इति तु कर्तव्यम् खलु। इति परिगणितेषु त्रलः तसश्च उदाहरणं दृष्टम्, उदाहरणद्वयं दृष्टम्। अन्येषां परिगणितानां प्रत्ययानाम् अपि तत्र उदाहरणानि अस्माभिः द्रक्ष्यन्ते अग्रिमपाठे। अद्य एतावदेव वयं पठित्वा अत्रैव पाठाय विरामं यच्छन्तः स्मः। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः पुनः नमः।